जारा शक्यप्तविद्वान् रविसत्ततस्स तमेव मानवृत इह भवति नान्यपन्थायनाय विद्यते यज्ञेय कण्ठदेवाः तानि धर्मादित्यतमाज्ञासन् ते अनाकं महिमान सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यस्सम्भूतपृथिवीरसा च विश्वकर्मणः समवर्तदानि तस्य त्वष्टादिजगत्त्वमेति तत्पुरुषत्वविश्वमाजानमग्नेः वेदा वेदं पुरुषं महान्तम् तमसत्तु दत्तान् बाले सर्वादिरूपादि शरीरा नामानि कृत्वादिनरास्ते दाता पुरस्तात् दौराजारा शक्तविद्वान् रविसत्ततस्स तमेवं विद्वानौत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिसरिगत्वे अन्तः जानमानो बहुधा विचार्यते तस्य धीरा परिजानन्ति योनिं ऐषीणां तिरेरसः यो देवैता तपति यो देवानां योगिता ऊयोते यैतो जातः नमो रुचाय प्राम्बरे रुचं सञ्जयन्तः देवा अग्ने तत्त्वं यस्वैवं नाम मनो विद्यात् तस्य देवा असुनशे कृष्णले लक्ष्मीजवत्यौ अघोराग्रे वास्ते नक्षत्राणि रूपम् अश्विनौ व्याप्तं स्तम्भनिशान अहुम्मनिशान सर्वं मनिशान तच्छन्द्योराग्निमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्ति नक्षत्रः स्वस्तिर्मातृदेव्यः पूर्णं टिकातु भेषजं सन्नो अस्तु विपदे